अष्टात्रिंशः सर्गः वायसवृत्तान्तकथनम्। ततः स कपिशार्दूलः तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यम् वाक्यविशारदः। युक्तरूपम् त्वया देवी भाषितम् शुभदर्शने सदृशम् स्त्रीस्वभावस्य साध्वीनाम् विनयस्य च। स्त्रीत्वान्न त्वम् समर्थासि सागरम् व्यतिवर्तितुम् मामधिष्ठाय विस्तीर्णम् शतयोजनमायतम्। द्वितीयम् कारणम् यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी। एतत्ते देवि सदृशम् पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवी ब्रूयाद्वचनमीदृशम्। रोष्यते चैव काकुत्स्थः सर्वम् निरवशेषतः चेष्टितम् यत्त्वया देवी भाषितम् च ममाग्रतः। कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत् समुदीरितम्। लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान्न महोदधेः सामर्थ्यादात्मनश्चैव मयैतत् समुदीरितम्। इच्छामि त्वाम् समानेतुम् अद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यथैतद् उदाहृतम्। यदि नोत्सहसे यातुम् मया सार्धमनिन्दिते अभिज्ञानम् प्रयच्छत्वम् जानीयाद् राघवो हि यत्। एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनम् मन्दम् बाष्पप्रग्रथिताक्षरम्। इदम् श्रेष्ठमभिज्ञानम् ब्रूयास्त्वम् तु मम प्रियम्। शैलस्य चित्रकूटस्य पादे पूवोत्तरे पुरा तापसाश्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्याह्यदूरतः। तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना तवाङ्के समुपाविशम्। ततो मां स समायुक्तो वायसः पर्यतुण्डयत् तमहम् लोष्टमुद्यम्य वारयामि स्म वायसम्। धारयन् स च माम् काकः तत्रैव परिलीयते न चाप्युपारमन्मांसात् भक्षार्ती बलिभोजनः। उत्कर्षन्त्याम् च रशनाम् क्रुद्धायाम् मयि पक्षिणे स्रस्यमाने च वसने ततो दृष्टा त्वया ह्यहम्। त्वयापहसिता चाहम् क्रुद्धा संलज्जिता तथा भक्षगर्धेन काकेन दारिता त्वामुपागता। आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशम् क्रुध्यन्ती च प्रहृष्टेन त्वयाहम् परिसान्त्विता। बाष्पपूर्णमुखी मन्दम् चक्षुषी परिमार्जति लक्षिताहम् त्वया नाथ वायसेन प्रकोपिता। परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहम् चिरम् पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः। स तत्र पुनरेवाथ वायसः समुपागमत् ततः सुप्तप्रबुद्धाम् माम् राघवाङ्कात् समुत्थिताम्। वायसः सहसागम्य विररादस्तनान्तरे पुनः पुनरथोत्पत्य विददार स माम् भृशम्। ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः वायसेन ततस्तेन बलवत् क्लिश्यमानया समया बोधितः श्रीमान् सुखसुप्तः परन्तपः। स माम् दृष्ट्वा महाबाहुः वितुन्नाम् स्तनयोस्तदा आशीविषयिव क्रुद्धः श्वसन् वाक्यमभाषत। केन ते नागनासोरु विक्षतम् वै स्तनान्तरम् कक्रीडति सरोषेण पञ्चवक्त्रेण भोगिना
वीक्षमाणस्ततस्तं वै वायसं समुदैक्षत नखैः सरुधिरैस्तीक्ष्णैः मामेवाभिमुखं स्थितं पुत्रः किल सशक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिं मतिमतां वरः सदर्भं संस्तरात् गृह्य ब्राह्मेणास्त्रेण योजयत् सदीप्त इव कालाग्निः जज्वालाभिमुखो द्विजम् सतं प्रदीप्तं चिक्षेप दर्भं तं वायसं प्रति ततस्तं वायसं दर्भः सोऽम्बरेऽनुजगामतम् अनुसृप्तस्तदा काको जगाम विविधां गतिम् त्राणकाम इमं लोकं सर्वं वै विचचारः स पित्रा च परित्यक्तः सुरैः सर्वैर्महर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतं निपतितं भूमौ शरण्यः शरणागतम् वदार्हमपि काकुत्स्थः कृपया पर्यपालयत् परिद्यूनं विषण्णं च सतमायान्तमब्रवीत् मोघं कर्तुं न शक्यं तु ब्राह्ममस्त्रं तदुच्यताम् हिनस्तु दक्षिणाक्षित्वत् शर इत्यतशोऽब्रवीत् ततस्तस्याक्षिकाकस्य हीनस्ति स्म स दक्षिणम् दत्त्वा स दक्षिणम् नेत्रम् प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयम् मत्कृते काकमात्रे तु ब्रह्मास्त्रम् समुदीरितम् कस्माद्यो माम् हरे त्वत्तः क्षमसे त्वम् महीपते स कुरुष्व महोत्साहः कृपाम् मयि नरर्षभा त्वया नाथ वदीनाथ ह्यनाथा इव दृश्यते आनृशंस्यम् परो धर्मः त्वत्त एव मया श्रुतः जानामि त्वाम् महावीर्यम् महोत्साहम् महाबलम् अपारपारमक्षोभ्यम् गम्भीर्यात् सागरोपमम् भर्तारम् ससमुद्राय धरण्या वासवोपमम् एवमस्त्रविदाम् श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रम् रक्षस्सु न योजयसि राघव न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः रामस्य समरे वेगम् शक्ता प्रतिसमीहितुम् तस्य वीर्यवतः कश्चित् यद्यस्ति मयि सम्भ्रमः किमर्थम् न शरैस्तीक्ष्णैः क्षयम् नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्य हेतोर्न माम् वीरः परित्राति महाबलः यदि तौ पुरुषौ व्याघ्रौ वा इवग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थम् मामुपेक्षतः ममैव दुष्कृतम् किञ्चित् महदस्ति न संशयः समर्थावपि तौ यन्माम् नावेक्षेते परन्तपौ वैदेह्या वचनम् श्रुत्वा करुणम् साश्रुभाषितम् अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः त्वच्छोकविमुखो रामो देवि सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम् इमम् मुहूर्तम् दुःखानाम् द्रक्ष्यस्यन्तमनिन्दिते तावुभौ पुरुषौ व्याघ्रौ राजपुत्रो महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्काम् भस्मीकरिष्यतः हत्वा च समरे क्रूरम् रावणम् सह बान्धवम् राघवस्त्वाम् विशालाक्षी नेष्यति स्वाम् पुरीम् प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवती तस्मिंश्च सीता सुरसुतोपमा उवाच शोकसन्तप्ता
हनुमन्तम् प्लवङ्गमम् कौसल्यालोकभर्तारम् सुषुवेयम् मनस्विनी तम् ममार्थे सुखम् पृच्छ शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यम् च विशालायाम् पृथिव्यामपि दुर्लभम् पितरम् मातरम् चैव सम्मान्याभिप्रसाद्य च अनुप्रव्राजितो रामम् सुमित्रा येन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थम् भ्रातरम् पालयन् वने सिंहस्कन्धो महाबाहुः मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्माम् समाचरन् ह्रियमाणाम् तदा वीरो न तु माम् वेद लक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रप्रियश्रेष्ठः सदृशश्वशुरस्य मे मत्तप्रियतरो नित्यम् भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्याम् तु तामुद्वहति वीर्यवान् यम् दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् सममार्थाय कुशलम् वक्तव्यो वचनान्मम मृदुर्नित्यम् शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणम् हरिसत्तमा राघवस्त्वत्समारम्भात् मयि यत्नपरो भवेत् इदम् ब्रूयाश्च मे नाथम् शूरम् रामम् पुनः पुनः जीवितम् धारयिष्यामि मासम् दशरथात्मजा ऊर्ध्वम् मासान्न जीवेयम् सत्येनाहम् ब्रवीमि ते रावणेनोपरुद्धाम् माम् निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वम् पातालादिव कौशिकीम् ततो वस्त्रगतम् मुक्त्वा दिव्यम् चूडामणिम् शुभम् प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास न ह्यस्य प्राभवद्भुजः मणिरत्नम् कपिवरः प्रतिगृह्याभिवाद्य च सीताम् प्रदक्षिणम् कृत्वा प्रणतः पार्श्वतस्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामम् शरीरेण तु निष्ठितः मणिवरमुपगृह्य तम् महार्हम् जनकनृपात्मजया धृतम् प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसंक्रमम् प्रपेदे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे वायसवृत्तान्तकथनम् नाम 38 सर्गः।